सर्वेभ्यो नमो नमः। वयं जानीमः अस्माकं सम्भाषणवर्गः, सम्भाषणं वयं संस्कृतेन अध्ययनं कुर्मः। इदानीं वयं ह्यः किं पठितवन्तः तत्र भवन्तः वीडियो तत्र पश्यन्ति, तो ह्यः किं पठितवन्तः स्मरणमस्ति? सः, सा, सः, एषः, सा, एषा, सा, एषा, सः, एषः, तत्, एतत्। एकमेकं वाक्यं वदन्ति। सः बालकः, एषः गायकः। उत्तमम्। तत् चित्रम् एतत् नेत्रम्। बहु सम्यक्। सः बालकः, सा बालिका, एषः कृष्णः, एषा बालिका, एतत् नेत्रम्, तत् व्यजनम्। किं व्यजनं? तत् व्यजनं। तत् किं? तत् व्यजनम्। अस्तु, अग्रे किञ्चित् अग्रे पठामः, अग्रे चलामः अद्य। मम नाम शिवम्। मम नाम शिवम्। अहं शिक्षकः। अहं शिक्षकः। अहं छात्रः। अहम् अध्यापकः। अहं गायकः। अहं वैद्यः। अहम् आरक्षकः। आरक्षकः, आरक्षकः। अहं गायकः। अहं गायकः। अहं नर्तकः। अहं कृषकः। अहं, मम नाम शिवम्। अहं गायकः। अहं शिक्षकः। आगच्छतु। अहं शिक्षकः, भवान् छात्रः। अहं शिक्षकः, भवान् छात्रः। अहम् अध्यापकः, भवान् कः? अहं छात्रः। उत्तमम्। अहं नायकः, भवान् कः? अहं गायकः। शोभनम्। अहं योद्धः, भवान् कः? अहम् आरक्षकः। भवान्। अहं गायकः। उत्तमं, सम्यक्। अहं छात्रः। अहं गायकः। अहं नायकः, भवान् कः? अहं छात्रः। छात्रः। शोभनम्। भवान्? अहं नर्तकः। उत्तमं। भवान् कः? अहं वैद्यः। सम्यक्। भवान् कः? भवान्। अहं भवान्। छात्रः, बालकः। नूतनं वाक्यं वदन्तु। यथा अहं, मम नाम शिवम्। अहं प्रधानमन्त्री। भवान् कः? अहं मुख्यमन्त्री। उत्तमम्। अहं मुख्यमन्त्री। शोभनं, बहु सम्यक्। अहं मुख्यमन्त्री। अहम् अर्चकः। भवान् कः? अहं गायकः। गायकः। शोभनं। भवान् अहं कः? गणेशः। भवान्? अहम् अधिवक्ता। भवान्? अहं राष्ट्रपति। भवान्? उत्तमं, बहु सम्यक्। इदानीं परस्पर परिचयम्। उत्तिष्ठतु। भवान् वदतु। अहं छात्रः। उत्तमम्। भवान् कः? छात्रः। भवान् कः? अहं सिंहः। अहं सिंहः। अरे वाह वाह, बहु शोभनं। सिंहः। सिंहः कथं ध्वनि करोति? म्याऊ म्याऊ करोति न, म्याऊ न करोति। सिंहः, बहु शोभनं। कोऽपि गजः अस्ति? अहं गजः। अहम् इन्द्रः। अहं कृष्णः। अहं श्यामः। अहम् अभिषेकः। अहं राजा। कोऽपि राज्ञः अस्ति? अहं शिरोध्वजः। अहं जनकः। अहं रामः। उत्तमम्। अस्तु, अग्रे चलामः। इदानीं
अहं भवान् इदानीं मम नाम शिवम् अहम् अध्यापकः भवती का भवती का भवती छात्रा भवती बालिका भवती अध्यापिका अहं छात्रः भवती का अहं छात्रा सम्यक् उत्तमम् अहम् आरक्षकः भवती का अहम् आरक्षिका सम्यक् अहम् आरक्षिका शोभनम् अहं गायकः भवती का अहं गायिका अहं गायिका शोभनम् अहम् अध्यापकः भवती का अहं गृहिणी शोभनम् अहं गृहिणी उत्तमं भवती अहं वैद्या शोभनं भवती का अहं लता शोभनम् अहं नर्तकी उत्तमम् अहं नर्तकी शोभनम् अहं नर्तकी नृत्यं करोति शोभनम् अहम् उत्तमम् इतोपि अहं वैद्या वैद्या शोभनम् अहं वैद्या उपचारं करोति एवं तत्र कर्णे स्थाप्य एवं तत्र पश्यति आम् ज्वरः अस्ति अस्ति तत्र हृदयं चलति अथवा न एवं तो नास्ति तत्र तिष्ठति चेत् भविष्यति मृत्यु किमपि न भविष्यति इदानीम् अग्रे परस्परं परिचयम् इदानीं बालिका बालिका मध्ये बालिकयोः तत्र छात्रा भवती का अहं गायिका भवती का बहु सम्यक् इदानीं बालकः बालिका मध्ये यथा अहं छात्रः भवती का अहं छात्रा भवान् कः यथा कोऽपि मिलति अस्माकं मित्रं किं करोति भवान् कः कोऽपि दूरवाणी आयाति अस्माकं हरि ओं महोदय अहं शिवं वदामि भवान् कः वदति अहं नरेन्द्रः प्रधानमन्त्री किं नरेन्द्र मोदी न नरेन्द्रः कोऽपि मित्रम् अस्ति नरेन्द्र मोदी दूरवाणीं न करोति इदानीं बालक बालिका मध्ये शोभनं बहु उत्तमम् अहं नायिका भवती का अहं गायिका भवान् कः एकवारम् अभ्यासं कुर्मः अहं वदामः भवन्तः अपि वदन्तु भवन्तः भवत्यः अहं भवान् भवती अहं नायकः भवान् गायकः भवती छात्रा अहं भवान् भवति इदानीम् अहम् अभिनयं करोमि भवन्तः वदन्तु अहं भवान् भवति उत्तमम् अहं भवान् भवति भवान् शोभनं बहु उत्तमम् अस्तु अग्रे श्वः परिचर्चां कुर्मः श्वः अग्रे इतोपि पठामः भवन्तः अभ्यासं कुर्वन्तु अहं भवान् भवति प्रयोगः कथं करणीयं भवन्तः अवगतवन्तः यदि न अवगच्छति चेत् भवन्तः वदन्तु लिखित्वा प्रेषयन्तु अत्र न ज्ञातं शब्दस्य कः अर्थः अहं स्पष्टमस्ति अहं भवान् अहं छात्रः भवान् गायकः भवान् गीतं गायति भवान् गायकः भवान् पठति पाठकः अहं पाठकः अहम् अर्चकः पूजां करोति अर्चकः शोभनम् अस्तु अग्रे श्वः चर्चां कुर्मः वन्दे संस्कृत मातरं सर्वेभ्यो नमो नमः धन्यवादः।